ब्राह्मणस्य सर्वमङ्गलप्राप्तवाभ्यार्थसिद्ध्यर्थं सकलैश्वर्यविभागराजसिद्ध्यर्थं भगवद्भागवतैङ्कर्यभिवृद्धिप्राप्तवाभ्यार्थसिद्ध्यर्थं रुक्मिणी सत्यभामा गोदानमोनि कृष्णस्वामिनः पादारविन्दे कमलारविन्दे पुष्पाशनं श्रीकृष्णाय नमः। ओं विष्णवे नमः। ओं वशत्तराय नमः। भूतभव्यप्रभुवे नमः। भूतप्रदे नमः। भूताय नमः। भूतात्मने नमः। भूतभावाय नमः। भूतात्मने नमः। परमात्मने नमः। मुक्तां ब्रह्माध्याय नमः। अव्याय नमः। ओं पुरुषाय नमः। ओं क्षेत्रज्ञाय नमः। अक्षराय नमः। योगाय नमः। योगविदां नेत्राय नमः। प्रधानपुरुषेश्वराय नमः। ओं नारसिंहवृषे नमः। ओं श्रीमदे नमः। ओं सौम्याय नमः। हिरण्मयी नमः। भास्करदे नमः। मादाराय नमः। मणेश्वर्याय नमः। ओं रुक्मिणी सत्यभामा प्राणदाय नवनीतकृष्णस्वामिने नमो नमः। पादारन्धकुलष्टोत्तर శతదివ్యనామార్చనం శంభోర్నమ్మావం சேமிச்சுக்கோங்க. நல்லகோர் பாட்டுலகங்கள் முன்றிலும் தான் நிறைந்த.